तृतीयायां शतरुद्रसहितायाम् अथ त्रयोदशोऽध्यायः। नन्दीश्वरोवाच शृणु ब्रह्मसूत प्रीत्या चरितं शशिमौलिनः सोऽविदीर्णो यथा प्रीत्या वैश्वानरगृहे शिव नाम्ना गृहपतिः सोऽभूत् गिलोकपतिर्मुने अग्निरूपस्तेजसश्च सर्वात्मा परमः प्रभुः नर्मदायास्तटे रम्ये पुरे धर्मपुरे पुरारी भक्तः पुण्यात्मा भवद्विश्वाश्वनरो मुनिः ब्रह्मचार्याश्रमे निष्ठो ब्रह्मयज्ञरतः सदा शाण्डलीयगोत्रः शुचिमान् ब्रह्मतेजो निधिर्विषि विज्ञाताखिलशास्त्रार्थः सदाचाररतः सदा शैवाचारप्रवीणोति लौकिकाचार्यविद्वरः चित्ते विचार्य गृहिणी गुणान्वेश्वानरः शुभान् उद्दुवाह विधानेन सोचिताकालकन्यकाम् अग्निशूलुषणरतः पञ्चयज्ञपरायणः षट्कर्मनिरतो नित्यं देवपितृतिथिप्रियः एवं बहुतिथे काले गते तस्याग्रजन्मनः भार्याया शुचिष्मती नाम भर्तारं प्राह सुव्रता नाथ भोगा मया सर्वे भुक्तावे त्वत्प्रसादतः स्त्रीणां सुमेचिता ये यस्यस्तवां समेत्य मुदावः एवं मे प्रार्थितं नाथ चिराय हृदि संस्थितं गृहस्थानां समुचितं त्वमेतदातुर्महसि विश्वानर उवाच किं देयं हि शुश्रोणि तव प्रियहितैषिणि तत्प्रार्थया महाभागे प्रायच्छाम्याविलम्बितं महेशि तु प्रसादेन मम किञ्चिन्न दुर्लभम् इहामुत्र च कल्याणी सर्वकल्याणकारिणः। नन्दीश्वरोवाच इत्यकर्णवचः पत्युस्तस्या सा पतिदेवता उवाच ऋष्यवदना करो बद्ध्वा विनीतिका शुचिस्मृत्युवाच वरयोग्यास्मि चैनाथ यदि देयो वरो मम महेशसदृशं पुत्रं देहि नान्यं वरं वृणे। नन्दीश्वरोवाच इति तस्य वचः श्रुत्वा ब्राह्मणः स शुचिव्रतः शरणं समाधिमाधाय प्रहृदेतत्समाचिन्तयत् अहो किं मे तया तन्व्या प्रार्थितं अतिदुर्लभं मनोरथ पथा दूरमस्तु वासा हि सर्वकृत् तेनैवास्या मुखे स्थित्वा वाक्स्वरूपेण शम्भुना व्याहृतं कोऽन्यथा कर्तुमुत्साहेत भवेदितम् इति संचिन्त्य सा मुने
नर उदारदिः तथा प्रोवाच तां पत्नीमेकपत्नी प्रतिस्थितः इत्थमाश्चास्य तां पत्नीं जगाम तपसे मुनिः यत्र विश्वेश्वरः साक्षात् काशीनाथोऽधिष्ठितः यत्र विश्वेश्वरः साक्षात् काशीनाथोऽधिष्ठिति प्राप्य वाराणसीं तूर्णं दृष्ट्वा ताममणिकार्णिकां तत्याज तापत्रयमपि जन्मशतार्जितं दृष्ट्वा सर्वाणि लिङ्गानि विश्वेश्वप्रमुखानि च स्नात्वा सर्वेषु कुण्डेषु वापि कूपसरःसु च नत्वा विनायकान् सर्वान् गौरीं शर्वा प्रणम्य च सम्पूज्य कालराजं च भैरवं पापभक्षणम् दण्डनायकमुख्यांश्च गणान् स्तुत्वा प्रयत्नतः आदिकेशवमुख्यांश्च केशवं परितोष्य च लोकार्कमुखसूर्यांश्च प्रणम्य स पुनः पुनः कृत्वा च पिण्डदानानि सर्वतीर्थेष्वतान्त्रितः सहस्रभोजनाद्रैश्च मुनीनि विप्रान् प्रतापर्यच्च महापूजोपचारैश्च लिङ्गान्यभर्च भक्तितः असकृच्चिन्तयामास किं लिङ्गं क्षिप्रसिद्धिदं यत्र निश्चलतामेति तपस्तनयकामयया क्षणं विचार्य सा मुनिरिति विश्वानरः सुधीः क्षिप्रं पुत्रप्रदं लिङ्गं वीरेशं प्रशशंस असङ्ख्ययाताः सहस्राणि सिद्धाः सिद्धिं गतास्ततः सिद्धलिङ्गमिति ख्यातं तस्माद्वीरेश्वरं परं वीरेश्वरं महालिङ्गमब्दम्भचार्यभक्तितः आयुर्मनोरथं सर्वं पुत्रादिकमनेकशः अहं त्वयत्र वीरेशं समाराध्य त्रिकालतः आशुपुत्रमवाप्स्यामि यथाभिलषितं श्रिया इति कृत्वा मतिं धीरो विप्रो विश्वानरः कृति चन्द्रकूपजले स्नात्वा जग्राह नियमं व्रति एकाहारोऽभवन्मासं मासं नत्ताशनोऽभवत् आयाचिन्ताशनो मासान् त्यक्ताशनः पुनः पयोव्रतोऽभवन्मासं मासं शाकफलाशनः मासं मुष्टितिलाहारो मासं पानीयभोजनं पञ्चगव्याशनो मासं चन्द्रायणव्रती मासं कुशाग्रजलभुङ्मासं शवसनभक्षणः एवमाप्तमितं कालं तथापसा तपोऽद्भुतं त्रिकालमर्चयदत्या वीरेशं लिङ्गमुत्तमम् अथ त्रयोदशे मासि स्नात्वा त्रिपथगाम्भसि प्रत्युष एव वीरेशं यावदायाति सा द्विजः तावद्विलोकयाञ्चक्रे मध्यलिङ्गं तपोघनः
विभूतिभूषणं बालामष्टवर्षकृतिं शिशुम् आकर्णायतनेत्राञ्च सुरक्तदर्शनाञ्छदं चारुपिङ्गजटामौलिं नग्नं प्रहसिताननं शैशवोचितनेपथ्या धारिणाचितिधारिणं पठन्तं श्रुतिसूक्तानि हसन्तं च स्वलीलया तमालोक्य मुदं प्राप्य रोमकुञ्चुकितो मुनिः प्रोच्चार हृदालाप नमो अस्तवति पुनः पुनः अभिलाषप्रदे पद्मे वृष्टिभिर्बालरूपिणं तुष्टाव परमानन्दं शम्भुं विश्वानरः कृति विश्वानर उवाच एकं ब्रह्म वा द्वितीयं समस्तं सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवस्थस्ते तस्मादेकं त्वां प्रपद्ये महेशम् कर्ता हर्ता त्वं हि सर्वस्य शम्भो नानारूपेष्वेकरूपोऽप्यरूप यद्वत् प्रत्यगधर्म एकोऽप्यनेकस्तसमान्यान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रोप्यं नैरः पूरस्तन्मृगाख्ये मरीचौ यद्यत् सद्वद्विश्वेगैव प्रपञ्चो यस्मिन्नज्ञाते तं प्रपद्ये महेशं तो ये शैत्यं दाहकत्वं चाब्रावाहो तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्येऽपि सर्पिर्यच्छम्भो त्वं ततस्तवां प्रपद्ये शब्दं ग्रहणस्य श्रावस्तवं हि जिघ्रस्याघ्राणस्तवं व्याघ्रान्द्रिरायासि दूरात् यक्षः पश्यैस्तवं रस्योऽज्ञप्यजिह्वः करस्तवां सम्यवेत्यातस्तवां प्रपद्ये नो वेद त्वामीश साक्षाद्विवेदो नो वो विष्णुर्विधाताखिलस्य नो योगीन्द्रा नेद्रामुख्यांश्च देवा भक्तो वेद त्वामागतस्तवां प्रपद्ये नो ते गोत्रं नो यज्जन्मापि नाशो नो वा रूपं नैव शीलं न देशः इत्थं भूतो अपीशवरस्तवं त्रिलोक्यः सर्वान् कामान् पूरयेस्तवं भजे त्वां तवतः सर्वे त्वं हि सर्वे समरारे त्वं गौरीशस्तवं च नाग्नोऽति शान्तः त्वं वै वृद्धस्तवं युवा त्वं च बालस्तत्त्वं यक्तिं नान्यतस्तवां नतोऽहं नन्दीश्वर उवाच स्तुत्वेति विप्रो निपापात भूमौ सम्बद्धपाणिर्भवतीह यावत् तावत्स्य बालोऽखिल वृद्धः प्रवोच भूदेवमतीव हृष्टः बालुवाच विश्वानर मुनिश्रेष्ठ भूदेवाहं तव्याद्य वै तोषितः सुप्रसन्नात्मा
वृणीष्व वरमुत्तमं तत उत्थाय हृष्टात्मा मुनिः विश्वानरः कृति प्रत्यब्रवीन्मुनिश्रेष्ठः शङ्करः बालरूपिणम् विश्वानर उवाच महेश्वर किं ज्ञातं सर्वज्ञस्य तव प्रभो सर्वान्तरात्मा भगवान् सर्वः सर्वप्रदो भवान् याञ्चज्ञां प्रतिनियुक्तं मां किं ब्रूषे दैन्यकारिणीम् इति ज्ञात्वा महेशान यथेच्छसि तथा कुरु नन्दीश्वर उवाच इति श्रुत्वा वचस्तस्य देवो विश्वानरस्य हि शुचिः शुचिव्रतस्याथ शुचिं स्मितवाब्रवीच्छुषु तव्या शुचे शुचिष्याम्यां योऽभिलाषः कृतो हृदि अचिरेणेव कालेन सा भविष्यत्य संशयं तव पुत्रत्वमिच्छामि शुचिष्मत्या महामते ख्यातो गृहपतिर्नाम्ना शुचिः सर्वमरप्रियः अभिलाष्टकं पुण्यं स्तोत्रमेतत्तव्येरितम् अब्धत्रिकालपठनात् कामदं शिवसन्निधौ एतत् स्तोत्रप्रपठनं पुत्रपौत्रधनप्रदं सर्वशान्तिकरञ्चापि सर्वापतिविनाशनं स्वर्गापवर्गसम्पत्तिकारकं नात्र संशयः सर्वस्तोत्रसममेतत् सर्वकामप्रदं सदा प्रातरुत्थाय सुस्नातो लिङ्गमायार्च शाम्भवम् वर्षं जपनिन्दं स्तोत्रं पुत्रः पुत्रवान् भवेत् अभिलाष्टाष्टकमिदं न देयं यस्य कस्यचित् गोपनीयं प्रयत्नेन महावन्द्या प्रसूतिकृत् स्त्रिया वा पुरुषेणापि नियमालिङ्गसन्निधो अब्धं तप्तमिदं स्तोत्रं पुत्रं नात्र संशयः नन्दीश्वर उवाच इत्युक्त्वान्तर्दधे शम्भुर्बालरूपः सतां गतिः सोऽपि विश्वानरो विप्रो हृष्टात्मा स्वगृहं ययौ इति श्रीशिवमहापुराणे तृतीयायां शतरुद्रसहितायां गृहपत्या अवतारवर्णनं नाम त्रयोदशोऽध्यायः। नमः शिवाय शिवजी सदा सहाय। नमः शिवाय शिवजी सदा सहाय।